ओम श्री महागणाधिपतये नमः। श्री महासरस्वत्यै नमः। श्री गुरुभ्यो नमः। हरिः ओम। अथ काली शान्तिस्तोत्रम्। ओम काली काली महाकाली कालिके पापहारिणे धर्ममोक्षप्रदे देवी गुह्यकाली नमोस्तुते। संग्रामे विजयं देहि धनं देहि सदा गृहे धर्मकामार्थसम्पत्तिं देहि काली नमोस्तुते। उल्कामुखे ललज्जिह्वे घोररावे भगप्रिये श्मशानवासिनि प्रेते शवमांसप्रिये नघे अरण्याचारिणि शिवे कुलद्रव्यमयीश्वरी प्रसन्ना भवदेवेशि भक्तस्य मम कालिके। शुभानि सन्तु कौलानां नश्यन्तु द्वेषकारकाः निन्दाकरा क्षयं पान्तु ये च हास्य प्रकुर्वते। ये द्विषन्ति जुगुप्सन्ते ये निन्दन्ति हसन्ति ये सूयन्ते च शङ्कन्ते मिथ्येति प्रवदन्ति ये ते डाकिनी मुखे यान्तु सदारसुतबान्धवाः पिबत्वं शोणितं तस्य चामुण्डा मांसमत्तु च आस्थे निचर्वयन्त्वस्य योगिनी भैरवीगणाः या निन्दा गमतन्त्रादौ या शक्तिषु कुलेषु या कुलमार्गेषु या निन्दा सा निन्दा तव कालिके। त्वन्निन्दाकारिणां शास्त्रे त्वमेव परमेश्वरी न वेदं न तपोदानं नोपवासादिकं व्रतं चान्द्रायणादिकृच्छं च न किञ्चिन्मानयाम्यहम् किन्तु त्वच्चरणां भोज सेवां जाने शिवाज्ञया त्वदर्चा कुर्वतो देवी निन्दापि सफला मम। राज्यं तस्य प्रतिष्ठा च लक्ष्मीस्तस्य सदा स्थिरा तस्य प्रभुत्वं सामर्थ्यं यस्य त्वं मस्तकोपरि धन्योऽहं कृतकृत्योऽहं सफलं जीवतं मम यस्य त्वच्चरणद्वन्द्वे मनो निविशते सदा। दैत्याः विनाशमायान्तु क्षयं यान्तु च दानवाः नश्यन्तु प्रेतकूष्माण्डा राक्षसा असुरास्तथा पिशाच भूतवेतालां क्षेत्रपाला विनायकाः गुह्यकाः घोनकाश्चैव विलीयन्ता सहस्रधा भारुण्डा जम्भकास्कन्दाः प्रमथाः पितरस्तथा योगिन्यो मातरश्चापि डाकिन्यः पूतनास्तथा भस्मी भवन्तु सपति त्वत्प्रसादात् सुरेश्वरि दिवाचरा रात्रिचरा ये च सन्ध्याचरा अपि। शाखाचरा वनचराः कन्दरा शैलचारिणः द्वेष्टारो ये जलचरा गुहाबिलचरा अपि स्मरणादेव ते सर्वे खण्डं खण्डा भवन्तु ते सर्पानागा यातु धाना दस्यु मायाविनस्तथा हिंसका विद्विषो निन्दा कराये कुलदूषकाः मारणोच्चाटनोन्मूला द्वेषमोहनकारकाः कृत्याभिचारकर्तारः कौलविश्वासघातकाः त्वत्प्रसादाज्जगद्धात्रे निधनं यान्तु तेऽखिलाः नवग्रहाः सतिथयो नक्षत्राणि च राशयः संक्रान्तयोऽब्धा मासाश्च ऋतुवो द्वे तथायने
कलाकाष्ठा मुहूर्ताश्च पक्षाहो रात्रयस्तथा मन्वन्तराणि कल्पाश्च युगानि युगसन्धयः देवलोकाः लोकपालाः पितरो वह्नयस्तथा अध्वरा निधयो वेदाः पुराणागमसंहिता एते मया कीर्तिता ये चान्ये नानुकीर्तिताः आज्ञया गुह्यकाल्यास्ते मम कुर्वन्तु मङ्गलम् भवन्तु सर्वदा सौम्याः सर्वकालं सुखावहाः आरोग्यं सर्वदा मेस्तु युद्धे चैव पराजयः दुःखहानिः सदैवास्तां विघ्ननाशः पदे पदे अकालमृत्युदारिद्र्यं बन्धनं नृपतेर्भयं गुह्यकाल्याः प्रसादेन न कदापि भवेन्मम सन्त्विन्द्रियाणि सुस्थानि शान्तिः कुशलमस्तु मे वाञ्छाप्तिर्मनसः सौख्यं कल्याणं सुप्रजास्तथा बलं वित्तं यशः कान्तिर्वृद्धिर्विद्या महोदयः दीर्घायुरप्रधृष्यत्वं वीर्यं सामर्थ्यमेव च विनाशो द्वेषकर्तॄणां कौलिकानां महोन्नतिः जायतां शान्तिपाठेन कुलवर्त्मधृतात्मनाम् इति श्रीकालीशान्तिस्तोत्रं सम्पूर्णम् सर्वे जनाः सुखिनः भवन्तु लोकाः समस्ताः सुखिनः भवन्तु ओं नमः शिवाय।